श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मनामानने सीमा शून्यकवित्ववर्षजननी या कापि कादम्बिनी मारारातिमनोविमोहनविधौ काचित्तमकन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पताम्। प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् कालिन्दीलहरीदशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः। तन्द्राहीनतमालनीलसुषमैः तारुण्यलीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संश्रयतां मनः मनसिजप्रागल्भ्यनाडिन्धमैः कम्पातीरचरैः घनस्तनभरैः पुण्याङ्कुरैः शाङ्करैः। नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति तेजस्सञ्चयपाटवेन किरणान् उष्णद्युतेर्मुष्णति काञ्चीमध्यगतापि दीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रम् अहो स्मृतापि तमसां निर्वापिका दीपिका। कान्तैः केशरुचां चयैः भ्रमरितं मन्दस्मितैः पुष्पितं कान्त्या पल्लवितं पदाम्बुरुहयोः नेत्रत्विषापत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्ची मध्यमहामणिर्विजयते काचित्कृपाकन्दली राकाचन्द्रसमानकान्तिवदना।